आशुतोष शशांक शेखर चंद्रमौलि चिदंबरा कोटि कोटि प्रणाम शंभो कोटि नमन दिगंबरा। आशुतोष शशांक शेखर चंद्रमौलि चिदंबरा कोटि कोटि प्रणाम शंभो।
ओम एतामा ओम प्रार्थयति वदु सौम्यं वायुराजमतापदेवतम् वादयुतो यत्यादिकतमः प्रजाः पुरोधा पुरोधाभिजायते पूज्यं जातवेदसं देवं महन्ति केतवः प्रसिद्धवाय सूर्यम् जेनापालुकाय सदा भुरण्यन्तं जना आनन्दं वरुणपश्यते बालाराज्यं समर्पयामि पंचास्नानां पाञ्चम्यः सरस्वतीमभ्यां विश्वतथा सरस्वती पञ्चः सोयसे भवतरितः पंचास्नानं समर्पयामि सुन्दरस्नानम् ॐ आपो हितामयोपसारोजीवधातुनां महेरणाय चक्षसे यो वः शिवतं मुर्शिरभाये देहनासतीव मातरः स्मारङ्गमामोरक्षितानि आपो यथा जनामि चन्दनां पान्दप्रवाहं स्वामिनीश्वरी वामोकधे सुमनो राज क्षमानं चतः अव्याधो भगवो भगवान् राजयामि योगान्यन्दरे हरिहत्तां समक्रान्ते पुष्पम् द्रव्यां प्राप्तं जावरे रसवसरार्थं मादते हिरण्यरूपा उभसो विरोग उभामिन्द्र उदितः आरोहतं मित्रगतं ततप्रचाताम् अदितिं तिथिं च मित्रोऽसि करुणोऽसि नवग्रहादिमण्डलदेवता धूम अधिदेवता प्रतिदेवता पंचलोकपाल सहित 10 दिक्पालेभ्यो नमः असंख्यात रुद्रेभ्यो नमः द्रव्यदक्षिणा